हॅलो फ्रेंड्स, नमस्कार. आज आपण ऐकणार आहोत संपूर्ण रुद्राभिषेक. वेदमूर्ती ईश्वरस्वामी कीर्तनकार छत्रपती संभाजीनगर यांच्या स्पष्ट आवाजामध्ये आपण ऐकूया संपूर्ण रुद्राभिषेक. पार्वतीपते शिव हर हर महादेव। सद्गुरुनाथ महाराज की जय। श्रीमद् जगद्गुरु पंचाचार्य महाराज की जय। संत शिरोमणि मन्मस्वामी महाराज की जय। शिवयोगे संगमेश्वर भगवान की जय। श्री रुद्राध्याय प्रारंभः। श्री रुद्राध्याये नमः। अभिषेकः। हरः वम् अस्य श्री रुद्रस्य प्रश्नस्य अनुष्टुप्छन्दः। अघोर ऋषिः संकर्षणमूर्ति स्वरूप योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता। अग्निक्रतुचन मायामिष्टिकायाग्ं शतरुद्रिय जपाभिषेकयोर्विनियोगः। ॐ सकलस्य रुद्राध्यायस्य श्री रुद्रो देवता। एका गायत्री छन्दः त्रिस्रनुष्टुभस्तिस्रः पङ्क्तयः सप्तानुष्टुभ द्वे जगत्य श्री परमेष्टि ऋषिः श्री पार्वती परमेश्वर प्रीत्यर्थे शतरुद्रीय जपेभिषेके च विनियोगः। अत करन्यासः। ॐ अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः। ॐ दर्शपूर्णमासात्मने तर्जनेभ्यां नमः। ॐ चातुर्मास्यात्मने मध्यमाभ्यां नमः। ॐ निरूढपशुबन्धात्मने अनामिकाभ्यां नमः। ॐ ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः। ॐ सर्वकृत्वात्मने करतालकरपृष्ठाभ्यां नमः। अथ अङ्गन्यासः। ॐ अग्निहोत्रात्मने हृदयाय नमः। ॐ दर्शपूर्णमासात्मने शिरसे स्वाहा। ॐ चातुर्मास्यात्मने शिखाय वषट्। ॐ निरूढपशुबन्धात्मने कवचाय हुम्। ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। ॐ सर्वकृत्वात्मने अस्त्राय फट्। ॐ भूर्भुवः सुवरमिति दिग्बन्धः। अथ ध्यानम्। अपातालनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुर ज्योतिस्फाटिकलिङ्गमौळिविलसत् पूर्णेन्दुवान्तामृतैः। अस्तोकाप्लुतमेकवारमनिशं रुद्रानुवाकान् जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्राभिषिञ्चेच्छिवम्। ब्रह्माण्डव्याप्तदेह वसितहिमरुचा भासमाना भुजङ्गैः। कण्ठे कालकपर्दा कलितशशिकला श्चण्डकोदण्डहस्ताः। त्रक्षा रुद्राक्षभूषा सुललितविभवा शाम्भवा मूर्तिभेदाः। रुद्राश्रयरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यं। शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णचिदानन्दं सदा शिवमहं भजे। साम्बजै नमः। पार्वतीपते शिव हर हर महादेव। ॐ नमः भगवते रुद्राय। हरः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तैष शिवतमा शिवं बभुवते धनुः। शिवा शरव्याय
तव तया न रुद्रं मृडय या ते रुद्रशिवा तनुरघोरा पापकाशिने तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशिः यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरे त्रतां कुरु माहिगंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसे यथा नः सर्वमिज्जगद यक्ष्मगं समना असत् अध्यवोचदधिवक्ता प्रथमो दैव्याभिषक् अहिगुंश्च सर्वाञ्जम्भे सर्वाश्च यातु धन्यः असौ यस्ताम्र अरुणौत बभ्रस्वमङ्गलः एचे मागुं रुद्रा अभितो दिक्ष श्रिता सहस्रश वैशाखुं हेडयीमहे असौ यौ वसर्पते नीलग्रीव विलोहितः उतैनं गोप अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टा मृडयाति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वा मुभयोरात्नियोर्जां याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनस्त्वगं सहस्राक्षशतेषुधे निशिर्यशल्यानां मुखा शिवाणस्मना भव वेज्यं दणकपर्दिन विशल्यो बाणवागुम् उत अणेषण्णस्येषव आबुरस्य निसङ्गदेः याते हेतिरमेडुष्टम हस्ते बभुवते धनुः तयास्मान् विश्वतस्त्वा मयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यां तते नमः बाहुभ्यां तव धन्वने परीते धन्वन हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरुषाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः इति प्रथमानुवाकः। ॐ नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमः नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः नमः सस्पिञ्जराय त्विषिमते पथीनां पतये नमः नमो बब्लुषाय विव्याधिने अन्नानां पतये नमः नमो हरिकेशाय पवितिने पुष्टानां पतये नमः नमः भवस्य हित्यै जगतां पतये नमः नमः रुद्राय तताविणे क्षेत्राणां पतये नमः नमः सूताय हन्त्याय वनानां पतये नमः नमः रोहिताय स्तपतये वृक्षाणां पतये नमः नमः मन्त्रिणे वाणिजाय
कक्षानां पतये नमो नमः भुवन्तये वारिवस्कृता यौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः इति द्वितीयोऽनुवाकः। ॐ नमः सहमानाय निव्याधिना अव्याधिनीनां पतये नमः नमः ककुभाय निषङ्गिने स्तेनानां पतये नमः नमः निषङ्गिनैषुधिमते तस्कराणां पतये नमः नमः वञ्चते परिवञ्चते स्थायूनां पतये नमः नमः नीचैरवे परिचराय रण्यानां पतये नमः नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमः नमः सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृताणां पतये नमः नमः उष्णेशिने गिरिचराय कुलञ्चानां पतये नमः नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमः नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः नमः आयचद्भ्यो विसृजद्भ्यश्च वो नमः नमो सद्भ्यो विद्यभ्यश्च वो नमः नमः आसीनेभ्यः शयानेभ्यश्च वो नमः नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमः नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमः नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः इति तृतीयोऽनुवाकः। ॐ नमः अव्याधिनेभ्यो विविध्यन्तिभ्यश्च वो नमः नमः उगनाभ्यस्त्रगुं हतेभ्यश्च वो नमः नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमः नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमः नमः गणेभ्यो गणपतिभ्यश्च वो नमः नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः महद्भ्यो क्षुल्लकेभ्यश्च वो नमः नमः रथिभ्यो रथेभ्यश्च वो नमः नमः रथेभ्यः रथपतिभ्यश्च वो नमः नमः सेनाभ्यो सेनानिभ्यश्च वो नमः नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः नमः कुलालेभ्यः करमारेभ्यश्च वो नमः नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः नमः मृगयोभ्यः श्वणेभ्यश्च वो नमः नमः श्वभ्यः श्वपतिभ्यश्च वो नमः इति चतुर्थोऽनुवाकः। ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च
नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षियसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शिभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्विप्याय च इति पञ्चमोऽनुवाकः। ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुध्नियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च शुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरुथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च इति षष्ठोऽनुवाकः। ॐ नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुदिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः शुद्ध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कुप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमो इद्ध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च इति सप्तमोऽनुवाकः। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनियसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च तारकाय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्थिर्थ्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फिन्याय च नमः सिकत्याय च प्रवाह्याय च इत्यष्टमोऽनुवाकः। ॐ नमः इरिण्याय च प्रपथ्याय च नमः कीगुंशीलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च
नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेयाय च नमः काट्याय च गौवरिष्ठाय च नमो हृदयाय च निविष्प्याय च नमः पागुंसव्याय च रथस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः उर्व्याय च सुर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय च भिघ्नते च नमः अक्षिदते च प्रक्षिदते च नमः वक्किरिकेभ्यो देवानागुंहृदयेभ्यो नमः वीक्षिणकेभ्यो देवानागुंहृदयेभ्यो नमः विचिन्वत्केभ्यो देवानागुंहृदयेभ्यो नमः आनिर्हतेभ्यो देवानागुंहृदयेभ्यो नमः आमिवत्केभ्यो देवानागुंहृदयेभ्यः इति नवमोऽनुवाकः। ॐ द्रापे अन्धसस्पते दरिद्रं नीललोहित येषां पुरुषाणामेषां पशूनां माभिर्मारोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनुशिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं मृडान रुद्रतनमयस्कृधे क्षयद्वीराय नमसा विधेमते यच्छं च योश्च मनुराय जे पिता तदश्याम तव रुद्रप्रणीतो माणमहन्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानवधिपीतरं मोतमातरं प्रियामाणस्तनुवः रुद्ररेरिषः माणस्तोके तनये मान आयुषिमान गोषो मान अश्वेषु रीरिषः वीरान्मान रुद्रभामितो वधिर्हविष्मन्तो नमसा विधेमते आराते गोग्न उत पुरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च न अधि च देव ब्रूयधा च न शर्म यच्छद्विबर्राः स्तुहि श्रुतं गर्तसदं युवानं मृगण्ण भीममुपहत्नुमग्रं मृडाचरित्रे रुद्रस्तवानो अन्यं ते अस्मन्निवपन्तु सेनाः परेणो रुद्रस्य हेतिर्वृणक्तो परित्वेषस्य दुर्मतिर्घायोः अवस्थिरामग्वद्भ्यस्तनुष्व मिडवस्तोकाय तनयाय मृडय मेडुष्टम शिवतम शिवाणस्य मना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं विभ्रदागहे विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयो अन्यमस्मनिवपन्तु ताः सहस्राणि सहस्रदा बाहुस्तव हेतयः
तासामिशानो भगवत् पराचीना मुखाकृधि इति दशमोऽनुवाकः। ॐ सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजनेव धन्वाणि तन्मसे अस्मिन् महत्यर्णवे अन्तरिक्षे भव अधि नीलग्रीव शितिकण्ठा शर्वा अधक्षमाचरः नीलग्रीवा शितिकण्ठा दिवगं रुद्रा उपसृतः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहितः ये भूतानामधिपतयो विशिखासकपरदिनः ये अन्येषु विविध्यन्ते पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलभ्युदाययुधः ये तीर्थानि प्रचरन्ते श्रुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजनेव धन्वाणि तन्मसे नमः रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये देवी येषामन्नं वातो वर्षमिश्वस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतिचिर्दशो दीचिर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तो तेयं विष्मो यश्चन द्वेष्टितं वो जम्भे ददामि इत्येकादशोऽनुवाकः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मक्षीयमामृतात् अथ चमकाध्यायः हरः ॐ अग्नावेष्ण सजोषसे मा वरदन्तु वाङ्गिरः द्युम्निर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धेतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पाणा च मे व्यानश्च मे सुश्च मे चित्तं च म आधितं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च मे आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्मा च मे वर्मा च मे गाणे च मे स्थाने च मे परगंसि च मे शरीराणि च मे इति प्रथमोऽनुवाकः। ॐ ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे महश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धारणं च मे वासश्च मे त्वेषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सुक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च म रुद्धं च मे रद्दिश्च मे क्लप्तं च मे क्लप्तिश्च मे
मतिश्च मे सुमतिश्च मे इति द्वितीयोऽनुवाकः ॐ शं च मे मायश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भागश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सुश्च मे प्रसुश्च मे क्षीरं च मे लयश्च मे ऋतं च मे अमृतं च मे यक्ष्मं च मे अनामयश्च मे जीवातुश्च मे दीर्घयुत्वं च मे अणमित्रं च मे अभयं च मे सुगं च मे शयनं च मे सुषा च मे सुदिनं च मे इति तृतीयोऽनुवाकः ॐ ऊर्क् च मे सुनृता च मे पायश्च मे रसश्च मे घृतं च मे मधु च मे सग्दिश्च मे सबितिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे वेबो च मे प्रभो च मे बाहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे अक्षितिश्च मे कुय्यवाश्च मे अन्नं च मे अक्षुच्च मे व्रीहश्च मे यावाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसूराश्च मे प्रियङ्गवश्च मे अनवश्च मे शामकाश्च मे निवाराश्च मे इति चतुर्थोऽनुवाकः ॐ अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे आयश्च मे सीसं च मे त्रापुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे विरुदश्च मे ओषधयश्च मे कृष्टपच्चं च मे अकृष्टपच्चं च मे ग्राम्याश्च मे पशव अरण्याश्च यज्ञेन कल्पतां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वासो च मे वसतिश्च मे कर्मा च मे शक्तिश्च मे अर्थश्च मे येमश्च मे इतिश्च मे गतिश्च मे इति पञ्चमोऽनुवाकः ॐ अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे अश्विनौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे देशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे इति षष्ठोऽनुवाकः ॐ अगंशश्च मे रश्मिश्च मे
अदाभ्यश्च मे अधिपतिश्च म उपागुंशुश्च मे अन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रवरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे अतिग्राह्याश्च म इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे महेन्द्रश्च म आदित्यश्च मे सवित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्निवतश्च मे हारियोजनश्च मे इति सप्तमोऽनुवाकः। ॐ इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे श्रोचश्च मे चमसाश्च मे ग्रवणश्च मे स्वरवश्च मे उपर्वाश्च मे दिशवणे च मे द्रोणकलशश्च मे वायव्याने च मे पुतभृच्च मे आदवनीयश्च म अग्निद्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोढाशाश्च मे पचताश्च मे अवभृतश्च मे स्वगाकारश्च मे इत्यष्टमोऽनुवाकः। ॐ अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे दितिश्च मे द्यौश्च मे शक्करिरङ्गुलयो दिशश्च मे यज्ञेन कल्पताम् ऋक् च मे सां च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतश्च मे व्रतं च मे अहोरात्रयोर्वृष्ट्या बृहद्रथं तरे च मे यज्ञेन कल्पताम् इति नवमोऽनुवाकः। ॐ गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे दित्यवाट् च मे दित्योही च मे पञ्चविश्वा च मे पञ्चवी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाट् च मे तुर्योही च मे पष्टवाश्च मे पष्टौही च म उक्षा च मे वशा च म वृषभश्च मे वेहश्च मे नड्वां च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पाणो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताग्म् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् इति दशमोऽनुवाकः। ॐ एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे
चतुश्चत्वारिगं षट्च मे अष्टाचत्वारिगं षट्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नीय शान्त्यायन शान्त्यश्च भवनश्च भुवनश्चाधिपतिश्च इत्येकादशोऽनुवाकः। ॐ इडादेवहुर्मनुर्यज्ञनिर्बृहस्पते ऋक्थामदाने शगंशिषद्विश्वे देवा सुक्तवाचः पृथिवी मातर्मामाहिगं शिरमधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तो शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावदितमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। अतः पाणिमन्त्रः। ॐ निधनपतये नमः निधनपतान्तिकाय नमः। ॐ ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः। ॐ हिरण्याय नमः हिरण्यलिङ्गाय नमः। ॐ सुवर्णाय नमः सुवर्णलिङ्गाय नमः। ॐ दिव्याय नमः दिव्यलिङ्गाय नमः। ॐ भवाय नमः भवलिङ्गाय नमः। ॐ शर्वाय नमः शर्वलिङ्गाय नमः। ॐ शिवाय नमः शिवलिङ्गाय नमः। ॐ ज्वालाय नमः ज्वाललिङ्गाय नमः। ॐ आत्माय नमः आत्मलिङ्गाय नमः। ॐ परमाय नमः परमलिङ्गाय नमः। ॐ एतत् सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयते पाणिमन्त्रं पवित्रम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः। सर्वभक्तानाम् अपमृत्युर्नश्यताम् आयुरारोग्य अभिवृद्ध्यर्थं सुखसमृद्धिप्रीत्यर्थे अद्यपर्यन्तं करिष्यमान रुद्राभिषेकसमाप्तिं करोमि। साम्ब जय नमः पार्वतीपते शिव हर हर महादेव।